अहम डॉक्टर एस.टी.के. श्रीरंगाचार्यः राजमहेन्द्रनगरात् आगतोऽस्मि। इदानीं कौण्डभट्टविरचित भूषणसारग्रन्थे विषयविवरणम् अद्य करोमि। अत्र पाठस्य मुख्यांशाः कारिकाग्रन्थे प्रथमश्लोकस्य विवरणं, पचति गच्छति एधते इत्यादि तिङन्तेषु फलव्यापारयोः उभयोरपि धात्वर्थत्वं, तत्र फलस्य लक्षणम् एवं व्यापारस्य च लक्षणम् इत्यन्यानि विषयानि अत्र मुख्यांशतया वच्मि। श्रीमद्भिः भट्टोजिदीक्षितैः विरचिते वैयाकरणमतोन्मज्जननामके कारिकाग्रन्थे प्रथमकारिका एवं वर्तते। प्रणिभाषिते भाष्याब्धेः शब्दकौस्तुभ उद्धृतः तत्र निर्णीयते एव अर्थः संक्षेपेण इह कथ्यते इति। वैयाकरणमतोन्मज्जननामक कारिकाग्रन्थरचनात् पूर्वमेव मया शब्दकौस्तुभ इति ग्रन्थः विरचितः। भगवता पतंजलि महर्षिणा महाभाष्य ग्रंथे ये दार्शनिक सिद्धांताः बहवः प्रतिपादिताः ते च सर्वे शब्दकौस्तुभ ग्रंथे मया स्पष्टीकृता एव। तत्र धात्वादि प्रकृतीनां तिङादि प्रत्ययानां च अर्धविचार प्रस्तुतः। एवमेव शब्दकौस्तुभे पशुपिशान्यके त्रिमिनि प्रोक्तं शाब्दिक सिद्धान्तं स्फोटस्वरूपं तथा तपरस्तत्कारस्य तस्य भावस्थतलौ लकर्मणिज भावे च कर्मकेभ्यः इत्येवमादिसूत्रव्याख्यान संदर्भे च शाब्दिकानां स्फोटसिद्धान्तः विस्तरेण मया स्पष्टीकृतः। अस्मिन् कारिकाग्रन्थे चतुस्सप्ततिः कारिकाः वर्तन्ते। तत्र 11 संख्याकारिकाः भर्तृहरिविरचितवाक्यपदीयग्रन्थात् उद्धृत्य अत्र निगदिताः। एवमेव अस्यादावुपधर्म्यं से भाव्ये अस्त्येव विभावना इति कारिकापि कुमारलभट्टपाद विरचित तंत्रवार्तिकम् इति ग्रन्थात् उद्धृता। ततो अन्याः अवशिष्टाः कारिकाः श्री भट्टोजिदीक्षित निर्मिता एव। मंगलाचरण श्लोके प्रणिभाषते भाष्याब्धेः शब्दकौस्तुभ उद्धृतः इति लेखने भट्टोजिदीक्षितस्य अयमाशयः। यदि शब्दकौस्तुभे उक्तानाम् अर्थानाम् आधुनिकोत्प्रेक्षः शंका वर्तते, भविष्यति च। यतो हि प्रणिभाषते भाष्याब्धे ये पाणिनीय सिद्धान्ताः उपदिष्टाः ते एव शब्दकौस्तुभे मया विस्तरेण कथिताः इति समाधानेन सा च शंका परास्ता। न केवलं दीक्षितेन उक्तं किन्तु महाभाष्यकारादिभिरुक्तमेव। अतः आधुनिकोत्प्रेक्षितत्वशंकापि नास्ति अस्मिन् ग्रन्थविषये।
तस्मात् महाभाष्यादि प्रामाणिक ग्रंथमूलकत्वेन भूषणसारस्यापि न अधिरुगोत्प्रेषितत्वशंका कर्तव्या इति दीक्षितानाम् आशयः। धात्वर्थविषये पाणिनीयानां नाम वैयाकरणानां सिद्धान्तः श्लोकरूपतया भट्टोजिदीक्षितैः एवम् उक्तम्। फलव्यापारयोः धातुः आश्रिये तु तिङस्मृताः फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम् इति। सुप्तिगन्तचयो वाक्यं क्रियावाकारकान्विता इति प्रमाणम् अनुसृत्य सुप्तिगन्तपदसमुदायः वाक्यम् इत्यभिधीयते। तदेव भगवता सूत्रकारेण पाणिनिमहर्षिणा सुप्तिगन्तं पदम् इत्युक्तं। लोकेपि वस्तुबोधकानि क्रियाबोधकानि च पदशब्देन अभिधीयन्ते। तत्र वस्तुबोधकानि कारकशब्देन शास्त्रे अभिधीयन्ते। यथा रामेण कृष्णेन पर्वतेन समुद्रस्य इत्येवं रीत्या तेषां सुबन्तमिति शास्त्रीयव्यवहारः। सुबन्तं नाम सुपु अन्ते यस्य तत् सुबन्तं। सुप् इत्यस्य को वार्थः इति शङ्कायां सोजसमोच्छष्टाभ्यां भिसकेभ्याम् इत्यादि सूत्रे सु इत्यारभ्य सुपः पकारेण आदिरञ्चेन सहेता इति सूत्रबोधित मार्गेण प्रत्याहारे कृते सुपु इति भवति। नाम सुप्रत्याहारघटकवर्णानां सर्वेषां सुपु इति व्यवहारः शास्त्रीयः। लोके रामः कृष्णः गौरी इत्येवं रीत्या पदानां प्रसिद्धिर्वर्तते। तत्र राम इति प्रातिपदिकात् तु सुप्रत्यये तस्य ऋत्वविसर्गौ रामः इति पदं सिद्ध्यति। तथैव कृष्ण इति प्रातिपदिकात् तु सोजसमोट् इति सूत्रेण अम्प्रत्यये कृष्णम् इति पदं सिद्ध्यति। एवं गौरी इति स्त्रीलिङ्गविषये गौरी इति प्रातिपदिकात् तु बहुवचनविवक्षायां सोजसमोट् इति सूत्रेण जस्प्रत्यये शुभादिकार्ये गौर्यः इति भवति। एते सर्वे सुबन्ता एव। येषां सर्वेषां पदमिति शास्त्रीया संज्ञा। एवमेव अष्टादशसङ्ख्याकाः तिपिदशजी सिप्तस्था इत्यादि सूत्रेण भगवता पाणिनिना तिबादिप्रत्ययाः उपदिष्टाः। तत्र ति इत्यारभ्य तिपिदशजी इति सूत्रे नकारेण प्रत्याहारे पूर्वोक्तरीत्या आदिरञ्जन सहेता इति सूत्रेण प्रत्याहारे तिङ्गु इति भवति। तिङ् इत्यस्य को वार्थः इति चेत् तिङ् अन्ते यस्य तत् तिङन्तम्। तादृशस्य तिङन्तस्य पदमिति संज्ञा सुप्तिगन्तं पदम् इति सूत्रेणैव। एवं यथा भूधातोः प्रथमपुरुषे एकवचने तिप्दचि इति सूत्रेण तिप्प्रत्यये भवति इति सिद्ध्यति। एवं नादृधातोः आत्मनेपदप्रत्यये ता इति नाथते इति भवति। एवं द्विधातोः तिप्प्रत्यये व्याकरणकार्ये
दीव्यतीति भवति। एवं रीत्या तिङन्तस्य तथा सुबन्तस्य च सुप्तिगन्तं पदमिति शब्दशास्त्रे व्यवहारः कृतः भगवता पाणिनिना। तत्र सुप्तिगन्तयोरुभयोर्मध्ये कस्य प्राधान्यं कस्य अप्राधान्यम् अथवा उभयोरपि प्राधान्यं वा इत्येवं शङ्कायां सुबन्तापेक्षया तिङन्तस्यैव प्राधान्यं शास्त्रे लोके च दृश्यते। यतोहि गच्छति पचति इत्यादि तिङन्तस्य क्रियावाचकी इति व्यवहारः सुप्रसिद्धः। वाक्ये यानि सुबन्तानि वर्तन्ते तेषां सर्वेषां तिङन्तपदबोध्य क्रियायामेव अन्वयः शास्त्रसम्मतः। यथा रामः वनं गच्छति इति वाक्यं वर्तते। तत्र रामः वनं गच्छति इत्येवं रीत्या त्रीणि पदानि वर्तन्ते। तत्र रामः वनौ इत्यादीनि सुबन्तानि, गच्छति इति तु तिङन्तं पदम्। एतादृशवाक्यश्रवणानन्तरं कः गच्छति इति प्रश्ने रामः गच्छति इति समाधानं च श्रूयते लोके। पुनः रामः कं प्रति गच्छति इति प्रश्ने रामः वनं प्रति गच्छति इति समाधानं च प्रसिद्धमेव। एवमेव चैत्रः स्थाल्यां काष्ठैः कृष्णाय ओदनं पचति इत्यस्मिन् वाक्ये इदं च वाक्यं लोके प्रसिद्धमेव खलु। तादृशवाक्यश्रवणानन्तरं कः पचति इति प्रश्ने चैत्रः पचति इति समाधानं श्रूयते। पुनः किं पचति इति प्रश्ने ओदनं पचति इति समाधानं च श्रूयते। पुनः कुत्र पचति इति प्रश्ने स्थाल्यां पचति इति समाधानं श्रूयते। कैः पचति इति प्रश्ने काष्ठैः पचति इति समाधानं, कस्मै पचति इति प्रश्ने कृष्णाय पचति इति समाधानं च लोकप्रसिद्धमेव। एवं रीत्या चैत्र स्थाल्यादि सुबन्तानां पचति इत्यादि तिङन्तपदबोध्यक्रियायामेव अन्वयः। यतोहि सर्वेषां प्रश्नानां तिङन्तेनैव समाधानं लोके दृश्यते। पचति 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 इत्येवं रीत्या कर्तृगतशङ्कायां पचति इति समाधानं, कर्मगतशङ्कायां पचति इति समाधानं, करणविषयशङ्कायां पचति इति समाधानं, भिन्न प्रश्नानां समाधानम् एकरूपेण वर्तते, पचति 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 इत्येवम्। अतः सर्वेषां सुबन्तानां पचति इति तिङन्तपदबोध्यक्रियायाम् अन्वयदर्शनात् तु सुबन्तापेक्षया सर्वात्मना तिङन्तस्य प्राधान्यं लोकतः शास्त्रतः अवगम्यते। फलव्यापारयोर्धातुराश्रयेतु तिङस्मृतः इति आदिमे श्लोके फलव्यापारयोः धात्वर्थत्वम् इत्युक्तम्। चैत्रस्तण्डुलं पचति, रामः वनं गच्छति इत्यादि वाक्येषु
गच्छति इत्यादि तिङन्तपदबोध्या या क्रिया नाम व्यापारः सा तिङ्प्रत्ययबोध्या वा अथवा तिङ्प्रत्ययप्रकृतिकधातुपदबोध्या वा इति शङ्कायां व्यापारः धातुवाच्य एव न तु प्रत्ययबोध्या इति भूवादयो धातवः इति सूत्रेण स्पष्टमवगम्यते। कथमिति चेत् भूवादयः इत्यत्र भूश्च वाश्च इति भूवौ, आदिश्च आदिश्च इत्युभयोः शब्दयोः याकशेषे आदि इति भवति। तत्र द्वन्द्वसमासे प्रथमः आदिशब्दः प्रभृतिवचनः, द्वितीयस्तु प्रकारवचनः। भूवौ आदि येषां ते भूवादयः इति बहुव्रीहिसमासः। भूप्रभृतयः वा सदृशाश्च ये वर्तन्ते गणपाठे पाणिनीये ते धातुसंज्ञाः इत्यर्थः। वा सादृश्यञ्च क्रियावाचकत्वेन, तथा च क्रियावाचिनो वादिगणपठिताश्च ये ते धातुसंज्ञाः भवन्ति इत्यर्थः। भूवादयो धातवः इति सूत्रादायाति। फलव्यापारयोर्धातुः इत्युक्तरीत्या फलमपि धातुवाच्यमेव। उभयोर्मध्ये व्यापारस्य प्राधान्यम् अस्तु, परन्तु धात्वर्थत्वम् उभयत्र सममेव, अतः फलमपि धातुवाच्यमेव। तर्हि किं नाम फलम् इति चेत् लोके पाकक्रियासु प्रवृत्त्युद्देश्ये यत् फलं मुख्यं तदेव धात्वर्थफलशब्देन उच्यते। यथा स्वर्गकामो यजेता इत्यत्र यागस्य फलं स्वर्गः। स्वर्गरूपफलमुद्दिश्येव यजमानस्य यजनक्रियायां प्रवृत्तेः लोके दर्शनात्। चैत्रस्तण्डलपचति इत्यादिषु भोजनार्थमेव खलु चैत्रः पाकक्रियायां करोति, न अन्यत् प्रयोजनम् उद्दिश्य। अतः तत्र प्रयोजनमेव फलम्। एवं फलप्रदस्य लोके रूढ्या तादृशार्थबोधकत्वेपि शास्त्रे पारिभाषिकार्थपरत्वमेव स्वीक्रियते शाब्दिकैः। भगवतः पाणिनेः एवं मुनित्रयस्य वचनमनुसृत्य, तथा च धात्वर्थव्यापारजन्यं यत् विकिलित्यादि तदेव परशब्देन अत्र अभिधीयते, न तु लोके यत् प्रसिद्धं प्रयोजनात्मकं तत्तु न भवति। एवं तर्हि फलव्यापारयोः धात्वर्थत्वम् उक्तं खलु। तत्र सर्वात्मना सुबन्तापेक्षया तिङन्तस्य प्राधान्यम् अस्ति इति शास्त्रतः उक्तं, परन्तु फलव्यापारयोः उभयोः समं प्राधान्यं वा उत फलापेक्षया व्यापारस्य प्राधान्यं वा आहोस्वितु व्यापारापेक्षया फलस्य प्राधान्यं वा इति पुनः शङ्का अत्र जायते। अत्र अयं भट्टोजिदीक्षितानाम् आशयः। लक्कर्मणिजभावे च कर्मकेभ्यः इति पाणिनिसूत्रेण सकर्मकेभ्यः धातुभ्यः कर्मणि कर्तरि च लडादयः विहिताः, लट् लिट् इत्येवमादयः। एवं अकर्मकेभ्यः धातुभ्यः कर्तृर्थे भावार्थे च
लड् लिडादयः विहिताः। यद्धात्वर्थफलव्यापारयोरुभयोः भिन्नाश्रयत्वं स धातुः सकर्मक इति शास्त्रीयव्यवहारः। यथा चेतृस्तृणदं पचति, अत्र फलव्यापारयोरुभयोरपि एकाश्रयत्वम् अथवा भिन्नाश्रयत्वम् इति चेत् चैत्रस्तृणदं पचति इत्यत्र फलव्यापारयोः एकाश्रयत्वं नास्ति, उभयोः भिन्नाश्रयत्वं। व्यापाराश्रयत्वं चैत्रे, फलाश्रयत्वं तण्डुले। अतः भिन्नाधिकरणवृत्तित्वेन अयञ्च पचधातुः सकर्मकः। यत्र फलव्यापारयोरुभयोः एकाश्रयत्वं स धातुरकर्मकः। यथा घटमस्ति, चैत्रस्वपति इत्यादौ। तत्र सत्तार्थकबहुधातोः अस्तित्वमेव फलं, तदनुकूलव्यापारः वर्तते एव, परन्तु सत्तारूपफलस्य तदनुकूलव्यापारस्य च उभयोरपि एकाश्रयत्वम्। एवं चैत्रस्वपति इत्यादावपि। एवञ्च यत्र फलव्यापारयोः एकाधिकरणवृत्तित्वं तत्र धातुः अकर्मकः इति स्पष्टम् अवसीयते। कर्तरिलकारे नाम चैत्रस्तृणदं पचति इत्यादौ विक्लिच्यनुकूलव्यापारः पचधात्वर्थः। तादृशव्यापाराश्रयत्वेन चैत्रस्य कर्तृत्वं, तज्जन्यौ यत्फलं विक्लिच्यादि। तादृशफलाश्रयत्वेन तण्डुलस्य कर्मत्वम्। एवं कर्तृलकारे व्यापारस्य विशेष्यत्वं, फलस्य विशेषणत्वं नाम अप्राधान्यम्। अयञ्च विशेषः अत्र वर्तते। कर्मदिगन्ते पचते तण्डुलश्चैत्रेण इत्यादौ चैत्रकर्तृकतण्डुलाश्रय विक्लिच्यनुकूलः व्यापारः इति बोधदर्शनात् फलापेक्षया व्यापारस्य प्राधान्यम् अवसीयते। अतः फलव्यापारयोरुभयोर्मध्ये व्यापारस्य प्राधान्यं, फलस्य तु अप्राधान्यमेव। चैत्रेण पक्वस्तण्डुलः इति कर्मकृदन्ते प्रयोगे चैत्रकर्तृकव्यापारजन्य विक्लिच्याश्रयाभिन्नः तण्डुलः इति बोधस्य दर्शनात् फलस्यैव व्यापारापेक्षया प्राधान्यं नाम विशेष्यत्वं, व्यापारस्य तु अप्राधान्यमेव। एतावता किमवसीयते, न सर्वात्मना व्यापारस्य प्राधान्यं, न सर्वात्मना फलस्य प्राधान्यमिति वक्तुं नैव शक्यते। कर्तृलकारे व्यापारस्य प्राधान्यं, फलस्य अप्राधान्यं। कर्मलकारे तावत् व्यापारस्य अप्राधान्यं, फलस्यैव विशेष्यत्वं प्राधान्यम् इति विशेषः। एवञ्च धातूपस्थाप्ययोरपि फलव्यापारयोः कर्मकृत्संभविव्याहारे विशेषणविशेष्यभावव्यत्यासः। एतदाशयेनैव ग्रन्थारम्भे प्रथमकारिकायां फले प्रधानं व्यापारः इति लिखितं। तत्र फले फलापेक्षया व्यापारः प्रधानम् इत्येको अर्थः। अन्यः अर्थः फले फलापेक्षया अप्रधानं व्यापारः। कथमिदं लभ्यते इति चेत्
भगवता पाणिनिना येङ्पदान्तादति इति सूत्रम् उक्तं। यथा हरे अव विष्णो अव इत्यवस्थायां येङ्पदान्तादति इति पूर्वरूपे पूर्वोत्तरवर्णयोः एकादेशे एकारे हरे वा विष्णो वा पररूपं भवति। पदद्वयस्य विग्रहे हरे अव विष्णो अव इति भवति खलु। एवञ्च एकपदान्तादति इति सूत्ररूपेण पूर्वरूपे हरे वा विष्णो वा इति वतु अत्रापि फले अप्रधानं व्यापारः फले प्रधानं व्यापारः उभयथा अर्थः सिद्ध्यति। यद्यपि क्रिया धातुवाच्य व्यापारः इति वक्तुं शक्यते, तथापि यत्र क्रियायां परिस्पन्दनं दृश्यते तत्रैव व्यापारः वर्तते इति वक्तव्यम्। यथा गच्छति पचति इत्यादौ तावत् परिस्पन्दनात्मिका क्रिया वर्तते, नाम चेष्टादिकं वर्तते, शारीरकचेष्टा दृश्यते खलु। अत्र धातुवाच्यव्यापारः इत्युक्ते तत्र घटते, परन्तु क्रियादिपद अभिहितक्रियाया अपि तदा धात्वर्थव्यापारशब्देन अभिधत्तुं शक्यते। को दोषः इति चेत् तत्रापि कारकारणयापत्तिः। सर्वेषां कारकाणां क्रियायामन्वयः अथवा सर्वेषां कारकाणां भावनायामेव अन्वयः इति दार्शनिकसिद्धान्तम् अनुसृत्य क्रिया इत्यादि पदाभिहितक्रियायापि धात्वर्थव्यापारे अन्वयः, स च दोषः प्रसज्यते। किञ्च तिष्ठति भवति अस्ति अत्र तावत् परिस्पन्दनात्मिकायाः क्रियायाः अभावात् व्यापारलक्षणस्य अव्याप्तिः। अत्र शारीरिकचेष्टा न दृश्यते खलु। सः अस्ति, चैत्रः अस्ति, घटो भवति इत्युक्ते तत्र सत्ता एव प्रतीयते, न तु तत्र व्यापारः परिस्पन्दनात्मिका क्रिया दृश्यते। अतः धातुवाच्यव्यापारः क्रिया इति वक्तुं न युक्तं। तस्मात् एवं वक्तुं शक्यते, साध्यत्वेन अभिधीयमाना या क्रिया अत्र शास्त्रे व्यापारशब्देन अभिधातुं शक्यते इति। एवं रीत्या अस्ति भवति तिष्ठति इत्यादीनामपि स्थित्यनुकूलादिव्यापारसाध्यत्वेन भानात् नातिव्याप्तिः। पुत्रम् आत्मनमिच्छति पुत्रीयति इत्यादावपि सन्नन्तस्थले एवं यङन्तादिस्थलेषु शब्दशक्तिस्वभावादेव तत्र प्रकृत्यर्थस्य भानात् तत्रापि न अव्याप्तिः। क्रियादिपद अभिहितक्रियायापि साध्यत्वेन क्रियादिपद अभिहितक्रियायाः साध्यत्वेन भानाभावात् न तत्र कारकाणाम् अन्वयापत्तिः। यतोहि पचति गच्छति इत्यादौ तावत् क्रिया साध्यत्वेन भासते। क्रिया इति पदोच्चारणे
तत्र साध्यत्वेन भानं नास्ति। अतः यत्र साध्यत्वेन भानं तादृशक्रियायामेव सर्वेषां कारकाणाम् अन्वयः अथवा कारकाणां भावनान्वयः इति सिद्धान्तः उपपद्यते। यद्यपि फलव्यापारयोर्धातुः इत्युक्तरीत्या व्यापारस्यैव फलस्यापि धात्वर्थत्वेन फलमपि साध्यं खलु। अतः परस्यापि व्यापारशब्दाभिधेयत्वं स्यात्। साध्यत्वेन भासमाना भावना अपरनामिका या क्रिया स एव व्यापारः इति व्यापारलक्षणं शास्त्रसम्मतं निर्दुष्टञ्च। भावना इत्यत्र उत्पद्यर्थकभूधातोः निच् प्रत्यये न्यासस्रन्धो युचु इति सूत्रेण भावे युच् प्रत्यये तस्य अनादेशे भावना इति रूपं सिद्ध्यति। नाम भवितुः विकृत्यादेः भवनानुकूलः फूत्कारादिः भावनाशब्देन अभिधीयते इत्यर्थः आयाति। यद्यपि येन रूपेण शक्तिग्रहः तेन रूपेणैव सोऽर्थः तत्पदेन अभिधीयते नान्येन रूपेण खलु। यथा रामादिशब्देषु रामत्वविशिष्टे शक्तिग्रहात् रामत्वेनैव रूपेण रामः अभिधीयते न तु राघवत्वेन अथवा दाशरथित्वेन वा। कुतः तेन रूपेण शक्तिग्रहाभावात्? रामत्वेनैव शक्तिग्रहः न तु राघवत्वेन खलु। यथा वा घटादिपदानां घटत्वविशिष्टे शक्तिग्रहः, अतः घटत्वेन रूपेणैव घटः अभिधीयते न तु द्रव्यत्वेन रूपेण। तस्मात् धातोः व्यापारत्वरूपेण शक्तिग्रहात् व्यापारत्वेनैव रूपेण व्यापारः अभिधीयते न तु साध्यत्वेन रूपेण इति शङ्कापि वर्तते। तथापि पचति इत्यस्य पाकम् उत्पादयति इति विवरणवाक्यं प्रसिद्धं। तादृशविवरणवाक्यात् क्रिया साध्यत्वेन भासते इत्यवगम्यते। धात्वर्थनिष्ठ क्रियांतर आकांक्षा अनुत्थापकतायाम् अवच्छेदकत्वमेव उत्पाद्यत्वम्। नाम पचति करोति इत्यादि तिङन्तश्रवणे क्रियांतर आकांक्षा नानुभूयते। अतः भावना अपरनामिका साध्यत्वेन भासमाना या क्रिया सा व्यापारशब्देनैव अभिधीयते। अयञ्च व्यापारः आत्मनिष्ठः कृतरूपो यत्नः, शरीरनिष्ठः फूत्कारादिश्च। एवं धातुवाच्यः व्यापारः फूत्कार अधःसंतापनत्व यत्नत्वादि तत्तद्रूपेण वाच्यः। पचति इत्यादौ तत्प्रकारकबोधस्य अनुभवसिद्धत्वात्। फूत्कारादीनां मध्ये यदा यो व्यापारः वक्तृबुद्धिस्थः तदा स एव व्यापारः धातुवाच्यः। यो धातुवाच्यः तदाश्रित्य कर्तृत्वम्। धातुवाच्य व्यापारवतां कर्णादिसंज्ञैव कर्तृकरणयोः इति। अतएव काष्ठैः पचति, काष्ठानि पचन्ति इत्यादि प्रयोगाः उपपद्यन्ते। अतएव
క్రియతే అవయవానాం క్రమేణ ఉత్పత్తి అనయా ఇది యౌగికార్థస్వీకార ఉపపద్యతే. తస్మాత్ గుణభూతైరవయవై సమూహక్రమజన్మనాం బుద్ధ్యా ప్రకల్పితాభేద క్రియేతి వ్యపదిశ్యతే. భర్తృహరిణ క్రియాసముద్దేశే వాక్యపదీయే క్రియాలక్షణం ఉక్తం. క్రమజన్మనాం ఇత్యస్య క్రమేణ పౌర్వాపర్యేణ జన్మ ఉత్పత్తి యేషాం తేషాం క్రియాజన్మనాం వ్యాపారాణం సమూహః క్రియా ఇత్యర్థః. అతయేవ ఏకా క్రియా ఇది యగ్విధాయకసూత్రస్య భాష్యవచనం ఉపపద్యతే తదేవత్ర ప్రమాణం. ఏవంచ ఫోత్కార అధస్సంతాపనత్వ తుల్యపరిధారణత్వాత్ యావంతః వ్యాపారాः వర్తంతే తేషాం సర్వేషాం వ్యాపారాణాం ధాతువాచ్య వ్యాపారేణ అభిధీయతే. ఏతావత अस्मिन् पाठे धात्वर्थविषये एतावत्पर्यन्तं वैयाकरणसिद्धान्तः क्रियायैव प्राधान्यं फलव्यापारयोः उभयोरपि धात्वर्थत्वं फलव्यापारयोः क्वचित् व्यापारस्य प्राधान्यं क्वचित् फलस्यापि प्राधान्यं तत्र फलस्य लक्षणं एवं व्यापारस्य लक्षणं तत्रापि व्यापारस्य साध्यत्वेन भाने प्रमाणादिकं विवरणञ्च एते विषयाः अत्र विचारिताः.